सुवैद्यादित्ये मादिति ब्रह्मणे आत्मविस्वाराज्यम् आत्मविमनसस्पतिम् वाक्परिश्चक्षुष्पदे श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरम् ब्रह्म सत्यात्मप्राणारामम् मनःआनन्दम् शान्तिसमृद्धमृतम् विविक्रासेन ज्योतिर्योगास्वच्छिग्रन्तरिक्षम् ज्योतिषावान्तरिषाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आवहोषणयो वनस्पतय आकाश आत्मा इत्यभिभूतम् अपाध्यात्मम् प्राणो व्यानो पान उदानः समानः चक्षुश्रोत्रम् मनोवाक् सर्गस्नाभास्थिमज्जा एतदधिविधाय शिरवोचन वाङ्गं वा इदगं सर्वम् वाङ्गेनैव वाङ्गस्पृणोतीति ओमिति ब्रह्मा ओमितीदगं सर्वम् ओमित्येतदनुकृतिः स्मः अभ्याश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओम शोमिति हस्त्राणि शकुंसन्ति ओमित्यध्वर्युः प्रतिकरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्षन्नाह ब्रह्मोपाप्तवादीति ब्रह्मैवोपाप्नोति स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराशीलः कवलितपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने देवेति नामोद्गल्यः प्रतिजनस्तद्धितवः अहं वृक्षश्चरेरिव कीर्तिपृष्ठं गिरेरिव ऊर्ध्वपवित्रवाहिनीवस्वमृतमस्मि द्रविणकं सहस्रसं सुमेधामृतोक्षितः निरिन्द्रिशङ्कोर्वेदानुवचनम् वेदमनोच्चाचार्योऽन्देवासिनमनुषास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा आचार्याय प्रियं धनमारुत्य प्रजातन्तुं मा व्यर्थेच्छैः सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भोज्येन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं एवं प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि योनितराणि यान्यस्माकं सुचरितानि तानि प्रयोगास्यानि योनितराणि एतेषास्मच्छ्रेयातुं सो ब्राह्मणाः तेषां प्रयासनेन प्रश्वसितव्यं श्रद्धयादेयम् अश्रद्धयादेयम् ध्रियादेयम् संविदादेयम् अथ यदि ते कर्मविचिकित्सा वा वृत्तविचिकित्सा वा स्यात् एतत्र ब्राह्मणाः